श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे 57 सर्गः। शोकाद्भ्रष्टस्वरमपि श्रुत्वा वानरयूथपाः श्रद्धधुर्नैव तद्वाक्यं कर्मणा तस्य शङ्किताः। ते प्रायमुपविष्टास्तु दृष्ट्वा गृध्रं प्लवङ्गमाः चक्रुर्बुद्धिं तदा रौद्रां सर्वान्नो भक्षयिष्यति। सर्वथा प्रायमासीनान् यदि नो भक्षयिष्यति कृतकृत्या भविष्यामः क्षिप्रं सिद्धिमितो गताः। ये तां बुद्धिं ततश्चक्रुः सर्वे ते हरियूथपाः अवतार्य गिरेः शृङ्गात् गृध्रमाहाङ्गदस्तदा। बभूव रुक्षरजो नाम वानरेन्द्रः प्रतापवान् ममार्यः पार्थिवः पक्षिन् धार्मिकौ तस्य चात्मजौ। सुग्रीवश्चैव वाली च पुत्रौ घनबलावुभौ लोके विश्रुतकर्माभूत् राजा वाली पिताममा। राजा कृत्स्नस्य जगतः इक्ष्वाकूणां महारथः रामो दाशरथिः श्रीमान् प्रविष्टो दण्डकावनम्। लक्ष्मणेन सह भ्रात्रा वैदेह्या सह भार्यया पितुर्निदेशनिरतः धर्म्यं पन्थानमाश्रितः। तस्य भार्या जनस्थानात् रावणेन हृता बलात् रामस्य तु पितुर्मित्रं जटायुर्नाम गृध्रराट् ददर्श सीतां वैदेहीं ह्रियमाणां विहाय सा। रावणं विरथं कृत्वा स्थापयित्वा च मैथिलीं परिश्रान्तश्च वृद्धश्च रावणेन हतो रणे। एवं गृध्रो हतस्तेन रावणेन बलीयसा संस्कृतश्चापि रामेण जगामगतिमुत्तमाम्। ततो मम पितृव्येण सुग्रीवेण महात्मना चकार राघवः सख्यं सोऽवधीत्पितरं मम। मम पित्रा विरुद्धो हि सुग्रीवः सचिवैः सह निहत्य वालिनं रामः ततस्तमभिषेचयत्। स राज्ये स्थापितस्तेन सुग्रीवो वानरेश्वरः राजा वानरमुख्यानां तेन प्रस्थापिता वयम्। एवं रामप्रयुक्तास्तु मार्गमाणास्ततस्ततः वैदेहीं नाधिगच्छामः रात्रौ सूर्यप्रभामिव। ते वयं दण्डकारण्यं विचित्य सुसमाहिताः अज्ञानात् प्रविष्टा स्म धरण्या विवृतं बिलम्। मयस्य मायाविहितं तद्बिलं च विचिन्वतां व्यतीतस्तत्र नो मासः
यो राज्ञा समयः कृतः। ते वयं कपिराजस्य सर्वे वचनकारिणः कृतां संस्थामतिक्रान्ताः भयात् प्रायमुपासिताः। क्रुद्धे तस्मिंस्तु काकुत्स्थे सुग्रीवे च सलक्ष्मणे गतानामपि सर्वेषां तत्र नो नास्ति जीवितम्। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 57 सर्गः।